హరి ఓం. శ్రీమన్నారాయణీయము 95వ దశకము ధ్యాన యోగము. ఆదౌ హైరణ్యగర్భీం తనుమ వికల జీవాత్మికామాస్థితస్త్వం జీవత్వం ప్రాప్య మాయా గుణగణఖచితో వర్తసే విశ్వయోనే తత్రోద్వృద్ధేన సత్వేన సత్వేన గుణయుగళం భక్తిభావం గతేన చిత్వా సత్వం చ హిత్వా పునరనుపహితో వర్తితా హే త్వమేవ ఆదౌ హైరణ్యగర్భీం తనుమ వికల జీవాత్మికామాస్థితస్త్వం జీవత్వం ప్రాప్య మాయా గుణగణఖచితో వర్తసే విశ్వయోనే తత్రోద్వృద్ధేన సత్వేన గుణయుగళం భక్తిభావం గతేన చిత్వా సత్వం చ హిత్వా పునరనుపహితో వర్తితా హే త్వమేవ సత్వోన్మేషాత్ కదాచిత్ ఖలు విషయరసే దోషబోధేపి భూమన్ భూయోప్యేషు ప్రవృత్తి సతమసి రజసి ప్రోద్ధతే దుర్నివారా చిత్తం తావద్గుణాశ్చ గ్రథితమిహ మిథస్థాని సర్వాణి రోద్ధుం తుర్యే త్వయ్యేక భక్తి శరణమితి భవాన్ హంసరూపీ న్యగాదీత్ సత్వోన్మేషాత్ కదాచిత్ ఖలు విషయరసే దోషబోధేపి భూమన్ భూయోప్యేషు ప్రవృత్తి సతమసి రజసి ప్రోద్ధతే దుర్నివారా చిత్తం తావద్గుణాశ్చ గ్రథితమిహ మిథస్థాని సర్వాణి రోద్ధుం తుర్యే త్వయ్యేక భక్తి శరణమితి భవాన్ హంసరూపీ న్యగాదీత్ సంతి శ్రేయాంసి భూయాంస్యపి రుచిభిదయా కర్మిణాం నిర్మితాని క్షుద్రానందాశ్చ శాంతా బహువిధగతయః
कृष्णतेभ्यो भवेयुः बहुविधगतयः कृष्णतेभ्यो भवेयुः त्वं चाचक्याथ सख्ये त्वं चाचक्यादसख्ये ननु महिततमां श्रेयसां भक्तिमेकाम् ननु महिततमां श्रेयसां भक्तिमेकाम् त्वद्भक्त्यानन्दतुल्यः त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषां खलु विषयजुषां सम्मदः केन वा स्यात् सम्मदः केन वा स्यात् सन्ति श्रेयांसि भूयांस्यपि रुचिभिदया कर्मिणां निर्मितानि क्षुद्रानन्दाश्च शान्ता बहुविधगतयः कृष्णतेभ्यो भवेयुः त्वं चाचक्याथ सख्ये ननु महिततमां श्रेयसां भक्तिमेकाम् त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषां सम्मदः केन वा स्यात् त्वद्भक्त्या तुष्टबुद्धेः त्वद्भक्त्या तुष्टबुद्धेः सुखमिह चरतो विच्युतासस्य चाशाः सुखमिह चरतो विच्युतासस्य चाशाः सर्वाः स्युः सौख्यमय्यः सर्वाहुः सौख्यमय्यः सलिलकुहरगस्येव सलिलकुहरगस्येव तोयैकमय्यः तोयैकमय्यः सोऽयं खल्विन्द्रलोकम् सोऽयं कल्विन्द्रलोकम् कमलजभवनं कमलजभवनं योगसिद्धिश्च हृद्याः योगसिद्धिश्च हृद्याः नाकाङ्क्षत्येतदास्तां नाकाङ्क्षत्येतदास्तां स्वयमनुपतिते स्वयमनुपतिते मोक्षसौख्येऽप्यनीहः मोक्षसौख्येऽप्यनीहः त्वद्भक्त्या तुष्टबुद्धेः सुखमिह चरतो विच्युतासस्य चाशाः सर्वास्युः सौख्यमय्यः सलिलकुहरगस्येव तोयैकमय्यः सोऽयं खल्विन्द्रलोकम् कमलजभवनं योगसिद्धिश्च हृद्याः नाकाङ्क्षत्येतदास्तां स्वयमनुपतिते मोक्षसौख्येऽप्यनीहः त्वद्भक्तो बाध्यमानोऽपि च त्वद्भक्तो बाध्यमानोऽपि च विषयरसैरिन्द्रिया शान्तिहेतोः विषयरसैन्द्रिया शान्तिहेतोः भक्त्यैवाक्रम्यमाणैः पुनरपि खलु भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः तैर्दुर्बलैर्नाभिजय्यः सप्ताचिर्दीपिताचिर्दहति किल यथा सप्ताचिद्दीपताचिद्दहति किल यदा भूरि दारुप्रपञ्चम् भूरिदारुप्रपञ्चम् त्वद्भक्त्योगे तथैव तद्भक्त्योगे तथैव प्रदहति दुरितम् प्रदहति दुरितं दुर्मदः क्वेन्द्रियाणां दुर्मदः क्वेन्द्रियाणां त्वद्भक्तो बाध्यमानोऽपि च विषयरसैरिन्द्रिया शान्तिहेतोः भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः
सप्ताचिर्दीपिताचिर्दहति किल यथा भूरिदारु प्रपञ्चम् त्वद्भक्त्योगे तथैव प्रदहति दुरितं दुर्मदः क्वेन्द्रियाणाम् चित्तार्द्रीभावमुच्चैर्वपुषि च चित्राद्धीभावमुच्चैर्वपुषि च पुलकं हर्षबाष्पं च हित्वा पुलकं हर्षबाष्पं च हित्वा चित्तं शुध्येत् कथं वा चित्तं शुद्ध्येत् कथं वा किमु बहु तपसा विद्यया वेदभक्तेः किमु बहु तपसा विद्यया वेदभक्तेः त्वद्गाथास्वादसिद्धाञ्जन त्वद्गाथासात्वसिद्धां जन सततमरीमृज्यमानोऽयमात्मा सततमरीमृज्यमानोऽयमात्मा चक्षुर्वत् तत्त्वसूक्ष्मम् चक्षुर्वत् तत्त्वसूक्ष्मम् भजति न तु तथाभ्यस्तया तर्ककोट्या तथा भक्त्यया तर्ककोट्या चित्तार्द्रीभावमुच्चैर्वपुषि च पुलकं हर्षबाष्पं च हित्वा चित्तं शुध्येत् कथं वा किमु बहु तपसा विद्यया वेदभक्तेः त्वद्गाथास्वादसिद्धाञ्जन सततमरीमृज्यमानोऽयमात्मा चक्षुर्वत् तत्त्वसूक्ष्मं भजति न तु तथाभ्यस्तया तर्ककोट्या ध्यानं ते शीलयेयम् समतनु सुखबद्धासनो नासिकाग्रन्यस्ताक्षः पूरकाद्यैर्जिता पवनपथश्चित्तपद्मं त्ववाञ्छम् ऊर्ध्वाग्रं भावयित्वा रविविधुशिखिनः संविचिन्त्योपरिष्टात् संविचिन्त्योपरिष्टात् तत्रस्थं भावये त्वाम् सजल जलधरश्यामलं कोमलाङ्गं ध्यानं ते शीलयेयं समतनुसुखबद्धासनो नासिकाग्रन्यस्ताक्षः पूरकाद्यैर्जित पवनपथश्चित्तपद्मं त्ववाञ्छम् ऊर्ध्वाग्रं भावयित्वा रविविधुशिखिनः संविचिन्त्योपरिष्टात् तत्रस्थं भावये त्वां सजलधरश्यामलं कोमलाङ्गम् आनीलश्लक्ष्णकेशं ज्वलितमकरसत्कुण्डलं मन्दहासस्यन्द्रार्द्रं कौस्तुभश्री परिगत
कौस्तुभश्री परिगत वनमालोरुहाराभिरामम् वनमालोरुहाराभिरामम् श्रीवत्साङ्कं सुबाहुं श्रीवत्साङ्कं सुबाहुं मृदुलसदुदरं मृदुलसदुदरं काञ्चनच्छायचेलं काञ्चनच्छायचेलं चारुस्निग्धोरुमम्भोरुह चारुस्निग्धोरुमम्बोरुह ललितपदं भावयेऽहं भवन्तम् ललितपदं भावयेऽहं भवन्तम् आनीलश्लक्ष्णकेशं ज्वलितमकरसत्कुण्डलं मन्दहासस्यन्दार्द्रं कौस्तुभश्री परिगतवनमालोरुहाराभिरामम् श्रीवत्साङ्कं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलम् चारुस्निग्धोरुमम्भोरुह ललितपदं भावयेऽहं भवन्तम् सर्वाङ्गेष्वङ्गरङ्गत्कुतुकमिति सर्वाङ्गेष्वङ्गरङ्गत्कुतुकमिति मुहुर्धारयन्नीसचित्तं मुहुर्धारयन्नीसचित्तं तत्राप्येकत्र युञ्जे तत्राप्येकत्र युञ्जे वदनसरसिजे सुन्दरे मन्दहासे वदनसरसिजे सुन्दरे मन्दहासे तत्रालीनं तु चेतः तत्रालीनं तु चेतः परमसुखचिदद्वैतरूपे वितन्वन् परमसुखचिदद्वैतरूपे वितन्वन् अन्यन्नो चिन्तयेयम् अन्यन्यो चिन्तयेयम् मुहुरिति समुपारूढ योगो भवेयम् मुहुरिति समुपारूढयोगो भवेयम् सर्वाङ्गेष्वङ्गरङ्गत्कुतुकमिति मुहुर्धारयन्नीशचित्तं तत्राप्येकत्र युञ्जे वदनसरसिजे सुन्दरे मन्दहासे तत्रालीनं तु चेतः परमसुखचिदद्वैतरूपे वितन्वन् अन्यन्नो चिन्तयेयम् मुहुरिति समुपारूढ योगो भवेयम् इत्थं त्वध्यानयोगे इत्थं त्वध्यानयोगे त्वध्यानयोगे सति पुनरणिमाद्यष्ट सति पुनरणिम्याद्यष्ट संसिद्धयस्ताः दूरश्रुत्यादयोऽपि ह्यहमहमिकया सम्पतेयुर्मुरारे त्वत्सम्प्राप्तौ विलम्बावहमखिलमिदम् नाद्रिये कामयेऽहम् त्वामेवानन्दपूर्णम् पवनपुरपते पाहि मां सर्वतापात् इत्थं त्वध्यानयोगे सति पुनरणिमाद्यष्ट संसिद्धयस्ताः दूरश्रुत्यादयोऽपि ह्यहमहमिकया सम्पतेयुर्मुरारे
त्वत्सम्प्राप्तौ विलम्बावहमखिलमिदं नाद्रिये कामयेऽहं त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात्. ధ్యాన యోగము అను 95వ దశకము సమాప్తము. నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద లక్ష్మీ నారాయణ నారాయణ గోవింద. హరి ఓం.